आरम्भं कुर्मः। आरम्भं करोतु रे। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्य धनहिरण्यात् कामे इति सूत्रपर्यन्तं वयं ह्यः दृष्टवन्तः। अद्य स्वाङ्गेभ्यः प्रसिते इति आरम्भः। स्वाङ्गेभ्यः प्रसिते इति द्विपदं सूत्रम्। स्वाङ्गेभ्यः प्रसिते इति द्विपदं सूत्रम्। तत्र कन् प्रत्ययविधायकं सूत्रं। तत्र कन् इति पदद्वयमनुवर्तते। अध्येताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति अधिकारः। स्वाङ्गेभ्यः सप्तम्यन्तेभ्यः प्रसिते अर्थे कन् स्यात् इत्यर्थः। प्रसिद्ध शब्दस्य अर्थः उत्सुकः इत्यर्थः। उत्सुकः इति प्रसिद्ध शब्दस्य अर्थः। तत्परः उत्सुकः नाम तत्परः इति। तत्र स्वाङ्गेभ्यः शरीरावयववाचि स्वाङ्गः। स्वाङ्गेभ्यः सप्तमी समर्थ स्वाङ्गेभ्यः प्रातिपदिकेभ्यः। तत्परः इत्यर्थे प्रसिद्धः इत्यर्थे कन् प्रत्ययः स्यात् इति सूत्रार्थः। तत्र स्वाङ्गेभ्यः सूत्रार्थः तु बालमनोरमायां दत्तमस्ति। स्वाङ्गेभ्यः सप्तम्यन्तेभ्यः प्रसिद्धे अर्थे कन् स्यात् इत्यर्थः। प्रसिद्धशब्दस्य अर्थः उत्सुकः तत्परः इत्यर्थः। तत्र एवमस्ति केशेषु प्रसिद्धः केशकः इति उदाहरणं। केशेषु प्रसिद्धः केशकः। केशेषु प्रसिद्धः इत्युक्ते यः केशालङ्कारं कर्तुम् उत्सुकः। केशालङ्कारं कर्तुम् उत्सुकः तदेव तत्र विवरणं दत्तं। तद्रचनायां तत्परः इत्यर्थः। वेणीरचनायां यस्य केशाः सन्ति स एव कर्तुं शक्नोति। केशेषु प्रसिद्धः केशकः इति अस्ति। तर्हि तद्रचनायां तत्परः इत्यर्थः। तद्रचनायाम् इत्युक्ते वेणीरचनायां तत्परः इत्यर्थः। केशेषु प्रसिद्धः इति केशशब्दः। केशशब्दात् कन् प्रत्ययः। कन् प्रत्यये सति किं भवति केशकन् इति स्थिते तत्र नकारस्य लोपः केशक इति शब्दः भवति। केशकः इति तत्र उदाहरणं। तावदेव तत्र अस्ति। तर्हि किं स्वाङ्गेभ्यः प्रसिते इति सूत्रम्। तदनन्तरसूत्रम् उदराढगाद्यूने आद्यूने इति अस्ति।
उदराठगाद्यूने इति अग्रिमं सूत्रम्। उदराठगाद्यूने उदरात् ठक् आद्यूने इति त्रिपदं सूत्रम्। तत्र पदत्रयम् उदरात् ठक् आद्यूने इति पदत्रयम्। प्रसिते तत्परे इत्यर्थः, उत्सुकः इत्यर्थे अस्ति नियमः। तत्र इत्यपि अनुवर्तते। पूर्वसूत्रात् प्रसिते इत्यनुवर्तते। प्रसिते तत्र इति अनुवर्ति। तथिताः ज्ञाप्रातिपदिकात् इत्यादिकं यथा पूर्वं भवति। तत्र आद्यूने इति शब्दः अस्ति। आद्यून शब्दः अस्ति। आद्यून शब्दः इत्युक्ते आदिः एव ऊनं यस्य इति आद्यूनम् इति अर्थः। आदिः एव ऊनम् अस्य इति आद्यून शब्दः। आद्यूनः इति कस्मिन् अर्थे प्रयुज्यते? यः सर्वदा भोक्तुम् इच्छति सः आद्यूनः। सर्वदा भोक्तुम् इच्छति सः। यदा सर्वदा उदरं परिमार्जयति, सर्वदा उदरं परिमार्जयति बुभुक्षा कारणेन, तदेव वदति अविजिगीषौ इति। अविजिगीषौ इति विजिगीषा इति जेतुम् इच्छा। अविजिगीषौ ठक् स्यात् कर्म अपवादः। यथा तस्य आशयः नाम यः बुभुक्षया अत्यन्तपीडितः उदरे प्रसितः, उदरं सर्वदा परिमार्जनं करोति। बहु बुभुक्षा अस्ति तस्य, सर्वदा बुभुक्षा अस्ति। आद्यूनः इति शब्दः तत्र। यः आद्यूनः भवति तर्हि सः तेन कारणेन सः सर्वदा उदरं परिमार्जयति, उदरे प्रसितः भवति। सः कः भवति? औदरिकः इति भवति। औदरिकः सः उदरं परिमार्जयति सर्वदा, उदरं प्रसिते, उदरे प्रसितः इत्यर्थे औदरिकः। परन्तु तस्य भावः किञ्चित् भिन्नः अस्ति। तत्र ठक् प्रत्ययः भवति। तत्रापि बुभुक्षा कारणेन उदरं परिमार्जयति चेत्, यदा यः विजिगीषायां करोति, विजिगीषा नाम यदा मल्लयुद्धादिकं करोति, मल्लयुद्धादिषु यः उदरं परिमार्जयति, यदा एवं सः मल्लयुद्धं कर्तुं पुरतः शत्रोः पुरतः स्थित्वा स्व उदरं परिमार्जयति, एवम् आगच्छतु अहं भवन्तं जेष्यामि इति यदा दर्शयति, सः भिन्नः भवति, सः विजिगीषार्थः भवति। तत्र तु अयं प्रत्ययः ठक् न भवति, तत्र कन् प्रत्ययः भवति। तद् दर्शयितुमेव उदरशब्दात् ठक् आद्यूने इति शब्दः दत्तः। अविजिगीषौ ठक् स्यात् इति। तत्र सूत्रार्थः सप्तम्यन्तात्, तत्र प्रसिद्ध इत्यर्थः। सप्तम्यन्तात् उदरशब्दात् आद्यूने प्रसिद्धे अर्थे ठक् इत्यभिप्रेत्य आद्यून शब्दं विवृण्वन् आह। आद्यून शब्दस्य विवरणमस्ति अविजिगीषौ इति। अविजिगीषौ इति दिवो अविजिगीषायाम् इति, अविजिगीषायामेव दिवो निष्ठानत्वविधानात् इति भावः। तत् क्षुधा पीडितः एव सन् उदरपरिमार्जने प्रसिद्धः, न तु मल्लाद्युद्धं विजिगीषयिष्यत्यर्थः। मल्लयुद्धं विजिगीषार्थं यः उदरं सम्यक् करोति, यः उदरे पञ्चवारं सः मर्दनं करोति अथवा परिमार्जयति इति, तत्र भिन्नः अर्थः भवति। सः तु उदरकः भवति। उदरकः इत्युक्ते मल्लः। उदरकः इत्युक्ते मल्लः। उदरकः मल्लः। अयं तु कः भवति? औदरिकः भवति। औदरिकः तु बुभुक्षितः, सः अत्यन्तं बुभुक्षितः इत्यर्थः तस्य इति शब्दद्वयं तत्र। तत्र भेदः अस्ति, अर्थभेदः अस्ति तत्र। अर्थभेदः तु भवति। यत्र बुभुक्षया अत्यन्तपीडितः उदरे प्रसिद्धः सः औदरिकः,
आद्यूने किम् आद्यूने इत्युक्ते अविजिगीष इत्यर्थे उदरकः उदरपरिमार्जनादौ प्रसक्त इत्यर्थः तस्य तु किं नास्ति तस्य बुभुक्षा नास्ति सः विजिगीषु अस्ति अपरेण सह मल्लयुद्धं कर्तुम् इच्छति इत्यर्थः एवं शब्दद्वयं तत्र सूत्रार्थः स्पष्टः तत्र उदरक इति मल्ल इति शेषः सः युद्धे पश्यतु सः हि युद्धे विजिगीषया उदरपरिमार्जनात् उत्सुकः भवति भवन्तः चलनचित्रेषु सर्वं दृष्टवन्तः स्युः यदा मल्लयुद्धं भवति मल्लाः परस्परमेवम् आगच्छन्ति चेत् एवमेवं तेषाम् उदरं वा हस्तं वा एवमेवं मर्दयति स्वयम् आत्मनः तद् विजिगीषा विजिगीषा इति भवति तत्र विजिगीषया भवति इत्यर्थः उदरपरिमार्जनादौ प्रसक्त इति विजिगीषयति इत्यर्थः विजिगीषयति इति शेषः अस्तु तर्हि उदरशब्दात् ठक् प्रत्ययः भवति ठक् प्रत्ययस्य उदर इक इक आदेशः भवति इक आदेशः भवति चेत् उदर इक अन्य सर्व यदादिवृद्धि इत्यादिकं भूत्वा पूर्वं वयं जानीमः यस्य दिज इत्याकारलोपादिकं भूत्वा तत्र किं भवति औदरिक इति रूपं भवति औदरिकः इति रूपं भवति अन्यथा यदा विजिगीषा अस्ति अविजिगीषा आद्यूनार्थः नास्ति तर्हि तत्र तु किं भवति तत्र तु उदरक इति शब्दः भवति पूर्वसूत्रेण कन् प्रत्ययः भवति शरीरावयव इति उदरपरिमार्जनात् प्रसक्ति इति सस्येन परिजातः इति अग्रिमं सूत्रम् सस्येन परिजातः कन् पूर्वसूत्रात् कन् इति अनुवर्तते न तु ठक् कन् स्वर्यते इति कन् स्वर्यते इत्युक्ते तत्र पूर्वसूत्रं कन् अस्ति अनन्तरं ठक् अपि अस्ति खलु द्वयम् आगतं खलु तत्र तर्हि कन् इत्येव कन् स्वर्यते इति कन् स्वर्यते इत्युक्ते तत्र स्वरविधिः अस्ति इति कृत्वा केवलं कन् इत्येव अनुवृत्तिः भवति ठक् इत्यस्य अनुवृत्तिः न भवति इत्यर्थः सस्य शब्दः गुणवाचकशब्दः सस्य शब्दः गुणवाची न तु धान्यवाची सस्य शब्दः उत्तमगुणं गुणं दर्शयति शस्य शस्य इत्युक्ते स्तुत्यः इत्यर्थे अस्ति सस्य शब्दः अत्र गुणवाची अस्ति शस्येन इत्यपि पाठान्तरमस्ति तेन कारणेन शस्येन वा सस्येन वा पाठान्तरमस्ति तत्र गुणेन परिजातः सम्बद्धः परिजातः इत्युक्ते सम्बद्धः इत्यर्थः तर्हि सस्य शब्दस्य गुण इत्यर्थः न तु धान्य सूत्रार्थः तृतीयान्तात् सस्य शब्दात् परिजात इत्यर्थे कन् प्रत्ययः स्यात् सन्निहितः ठगेव कुतो न अनुवर्तते इत्यतः कन् स्वर्यते न तु ठग् इति तत्र नियमः अस्ति खलु भवन्तः जानन्ति अतः यत्र स्वरविधिः अस्ति चेत् तत्र तदेव तस्यैव अनुवृत्तिः भवति सर्वेषाम् अनुवृत्तिः करणीया इति नास्ति स्वरितत्वप्रतिज्ञायां तु पाणिनीयपरम्परैव प्रमाणम् आम् स्वरितः तु तत्र न दृश्यते कथम् अवगन्तुं शक्यते इति चेत् स्वरितत्वप्रतिज्ञायां तु पाणिनीयपरम्परैव प्रमाणम् परम्परया चलति तत्र प्रमाणं परम्परा अस्ति प्रमाणम् एवं विशेष एतत् नास्ति परम्परया यद्भवति तदेव शंसु स्तुतौ इति धातु कर्मणि यति शस्य शब्दः स्तुत्यपर्यायः स्तुत्यश्च गुण एव इति भावः परिजात इत्यस्य विवरणं सम्बद्ध इति परिजात शब्दस्य सम्बन्ध इत्यर्थः तो सस्य शब्दस्य अर्थः स्तुत्यः सस्य शब्दस्य अर्थः स्तुत्यः इत्यर्थः सूत्रार्थः तृतीयान्तात् सस्य शब्दात् परिजात इत्यर्थे कन् स्यात् इत्यर्थः कन् प्रत्ययः भवति परिजात इत्यर्थे सम्बद्धः तर्हि सूत्रार्थं पश्यतु तत्र पश्यतु इदानीम् उदाहरणं पश्यतु सस्येन गुणेन परिजातः
संबद्धः सस्यकः सस्यकः कः साधुः सस्यकः साधुः सज्जनः साधुः सन्यासी इत्यर्थः सः गुणेन संबन्धितः भवति तर्हि सस्यशब्दात् कन् प्रत्ययः सस्यशब्दात् कन् प्रत्ययः भवति आकर्षादिभ्यः कन् इति सूत्रात् कन् प्रत्ययस्य अनुवृत्तिः अस्ति तत्र सस्यशब्दः साधुः इत्यर्थे सज्जनः इत्यर्थे सस्यकः इति शब्दः नवीनः शब्दः सस्यकः इत्युक्ते सज्जनः इत्यर्थः सः सस्यकः अस्ति इत्युक्त्वा पुनः सज्जनः इत्यपि वक्तव्यं भवति अन्येन अवगच्छन्ति जनाः कारणं तस्य शब्दस्य तावान् प्रचारे प्रचलितः शब्दः न दृश्यते अंशं हारी इति अग्रिमं सूत्रम् अंशं हारी अंशं हारी इत्यत्र तत्र अंशं हारी इति द्विपदं सूत्रम् तत्र हारी इति आवश्यके णिनिः अत एव तद्योगे षष्ठीन अंशको दायातः इति विवरणमस्ति सूत्रार्थः तु एवं भवति अंशं हारी इति तत्र एवमस्ति हारी हारी इत्युक्ते यः हरणं करोति इति णिनि प्रत्ययान्तः शब्दः हारी कन् प्रत्ययः भवति द्वितीया समर्थ प्रातिपदिकेभ्यः द्वितीयान्तात् अंशशब्दात् अंशम् इति शब्दस्य निर्देशः अस्ति द्वितीयान्तात् अंशशब्दात् हारी इत्यर्थे कन् स्यात् इत्यर्थः द्वितीयान्तात् अंशशब्दात् हारी इत्यर्थे कन् प्रत्ययः स्यात् इत्यर्थः तत्र णिनि प्रत्ययः अस्ति हारी इत्यत्र णिनि प्रत्ययः कृत् प्रत्ययः अस्ति तर्हि तत्र अंशम् इति कथं द्वितीया भवति णिनि भवति चेत् कृद्योग षष्ठी भवितुम् अर्हति खलु कर्तृकर्मणोः कृति इति कृद्योग षष्ठी भवितुम् अर्हति खलु इति प्रश्नः तस्य उत्तरमस्ति तत्र किञ्चित् विशिष्टार्थे अस्ति आवश्यकार्थे अस्ति आवश्यक आधमर्ण्ययोः इति तत्र कश्चन नियमः अस्ति तेन नियमेन तत्र किं भवति तत्र कर्तृकर्मणोः कृति इति षष्ठी विभक्ति प्राप्तं भवति चेदपि अकेनोर्भविष्यदाधमर्ण्योः अकेनोर्भविष्यत्याधमर्ण्योः आधमर्ण्ययोः इति सूत्रेण तत्र कृद्योग षष्ठी निषेधः अस्ति भवन्तः जानन्ति कारकप्रकरणे एतत् सूत्रमस्ति अकेनोर्भविष्यति अकेनोर्भविष्यति आधमर्ण्ययोः इति सूत्रं स्मरतु अन्यथा पश्यतु तत्र तस्य निषेधः भवति तत् कृद्योग षष्ठी निषेधः अस्ति कृद्योगे द्वितीया भवति तेन कारणेन तत्र अंशं हारी इति प्रयोगः तद् विवरणं दत्तं तत्र हारी इति आवश्यके णिनि प्रत्ययः आवश्यकार्थे अत एव तद्योगे इति कृत् प्रत्यययोगे णिनि इति कृद्योगे षष्ठीना इत्युक्ते कर्तृकर्मणोः कृति इति कृद्योग षष्ठी निषेधः अस्ति अत्र तु किं भवति द्वितीया भवति तत्र अंशशब्दात् पश्यतु हारी इति चोरीकरण तथार्थः नास्ति हरे इति अंशहरः भागं स्वीकरोति यः
यदा तत्र अंशां हारीति अंशकः यदा परम्पराया दायादः इत्यर्थः। दायादः नाम किमस्ति? दायादः नाम परम्परया यत् प्राप्तं तस्य हिस्सा, तस्य भागं यः प्राप्नोति सः अस्ति अंशकः। यदा गृहे पितुः पितामहस्य वा किमपि स्वम् अस्ति तस्य भागः भवति एकैकस्य एतावत् पर्यन्तम् इति। यदा कस्यचित् 50 एकर् परिमितं क्षेत्रमस्ति तर्हि 5 जनेभ्यः तद्दत्तम्, एवं 1 2 3 4 इति। ते सर्वे अंशकाः, ते सर्वे अंशकाः दायादः इत्यर्थः। दायादः इति अपरशब्दः तस्य, दायादः इति शब्दः भवति तस्य। एवं तस्य विवरणमस्ति। तर्हि पश्यतु, अंशकः शब्दः तु सरलः। अंशशब्दात् कन् प्रत्ययः भवति चेत् अंशक इति शब्दः भवति। अग्रिमं सूत्रं तन्त्रात् अचिरापहृते इति। अग्रिमं सूत्रं तन्त्रात् अचिरापहृते इति। तन्त्रात् अचिरापहृते इति शब्दद्वयं, पदद्वयमस्ति अत्र। तन्त्रात् अचिरापहृते इति पदद्वयम्। अनुवृत्ति अस्ति कन् अनन्तरं तद्धिताः इत्यादि यथा पूर्वं भवति। अचिरा अपहृतः इत्युक्ते अत्रापि अपहृतशब्दस्य चौर्यम् इत्यर्थः नास्ति, सद्य निष्कासितम् इत्यर्थः। अचिरा अपहृतम् इदानीमिदानीम् इत्यर्थः। इदानीम् तत्कालम् अस्मिन्नेव समये निष्कासितं ततः इति। यदा उदाहरणेन तद् स्पष्टं भवति। तन्त्रकः पटः, तन्त्रकः पटः इति उदाहरणं पश्यतु। तन्त्रकः इति कथमस्ति? यदा तत्र तन्तुवायाः यदा वस्त्राणां निर्माणं कुर्वन्ति तद् अस्ति तन्त्रम् इत्युच्यते। तत्र तन्त्रमिति वदति तस्य नाम। तन्त्रशब्दात् तस्य अर्थः तन्त्र इति वदति। तस्मात् इदानीमेव निष्कासितं बुन्कर्, इदानीमेव निष्कासितम् इत्यर्थे तन्त्रकः पटः। अर्थात् इदानीं तस्य निर्माणं कृत्वा तस्मात् यन्त्रात् निष्कासितः पटः इत्यर्थे तन्त्रकः पटः इति। प्रत्यग्र इत्यर्थः इति। तदेव तत्र इदानीं तस्य निर्माणं कृतं, सत्वरं ततः निष्कासितं तस्मात् यन्त्रात्, तादृशं वस्त्रम् इति। तन्त्रात् अचिरापहृतः इति अर्थे तन्त्रक इति शब्दः। तन्त्रक इति शब्दः। अचिरेण कालेन अपहृतः इत्यर्थे एवमस्ति। अचिरेण कालेन अपहृतः इत्यर्थे अचिरापहृतः इति शब्दः। अचिरेण कालेन अपहृतः इति अचिरापहृतः। कालाः परिमाणिना इति तत्र सूत्रमस्ति। तेन सूत्रेण तत्र समासः भवति। तन्त्रात् अचिरापहृते इति तावदेव वक्तव्यं। कन्विधायकं सूत्रं, सूत्रार्थः तु मनोरमायां स्यादेव। तन्त्रशब्दात् अस्तु, तन्त्रशब्दात् पञ्चम्यन्तात् अचिरापहृते अर्थे कन् इत्यर्थः। तन्त्रं नाम तन्तुवायशलाका। पश्यतु, तन्त्रं नाम तन्तुवायस्य शलाका, तदेव तन्त्रम् इत्युच्यते। वस्तुतः अचिरेण कालेन अपहृतः, अचिरापहृतः, कालाः परिमाणिना इति समासः। प्रत्यग्र इत्यर्थः। प्रत्यग्र शब्दस्य कः अर्थः? नूतनः इत्यर्थः। प्रत्यग्र शब्दस्य नूतन इत्यर्थः।
नूतनः इत्यर्थः भवति। तर्हि तत्र इदानीं किमपि तथा वक्तव्यं सर्वं स्पष्टं। तत्र तन्त्रशब्दस्य विवरणमपि अस्ति। तन्तुवायशलाका इति भवति। तन्तुवायस्य यः शलाका भवति, भवन्तः तन्तुवायस्य कार्यं दृष्टवन्तः चेत् अवगन्तुं शक्यते। तन्मध्ये एकः शटिल् कार्क् इव तद् एवं चलति, अस्मिन् पार्श्वे अपि चलति तस्मिन् पार्श्वे अपि चलति एवं। तत्रैव तन्तुः भवति। तद् एका शलाका इतः अस्मिन् पार्श्वे गच्छति पुनः अस्मिन् पार्श्वे आगच्छति इति पुरातनकालस्य तद् यन्त्रमस्ति। तद् तन्तुवायशलाका इत्युच्यते। तद् यदा समाप्तं भवति तद् निष्कासयति, ततः वस्त्रं निष्कासयति, एवमस्ति। चन्द्रकः इति शब्दः। तन्त्रकः पटः इति प्रत्यग्र इत्यर्थः, नूतनः इत्यर्थः। अग्रिमं सूत्रं ब्राह्मणकोष्णिके संज्ञायाम् इति अग्रिमं सूत्रम्। ब्राह्मणक उष्णिके, ब्राह्मणक उष्णिके इति शब्दद्वयं। ब्राह्मणकोष्णिके इति ब्राह्मणकशब्दः अस्ति, उष्णिकशब्दः अस्ति, शब्दद्वयं। संज्ञायां, संज्ञार्थे कन् प्रत्ययविधायकं सूत्रं। पूर्वं यदा उक्तं तदेव कन् इति अनुवर्तते, तद्धिताः इत्यादिकं भवति। विशेषपरिस्थितौ शब्दद्वयस्य निपातनं करोति। अत्र निपाति विधिसूत्रं निपातनं करोति। अत्र संज्ञाविषये तत्र किं भवति, तत्र आयुधजीवी विषय ब्राह्मणशब्दात्, अर्थात् आयुधजीविनः ब्राह्मणाः यस्मिन् देशे सः ब्राह्मणकः देशः इति अस्ति। अर्थात् तत्र आयुधजीविनः भवन्ति, ते आयुधेन जीवनं कुर्वन्ति ब्राह्मणाः, तदेव आयुधकः इति। आयुधजीविनः ब्राह्मण एतादृश उदाहरणानि इतः पूर्वमपि आयुधजीविविषये पूर्वम् उक्तमस्ति। यदा तद्धितप्रकरणे वयम् इतः पूर्वमपि एकत्र अहं स्मरामि, आयुधजीविनः ब्राह्मणाः इति विषयः आगतः अस्ति। आयुधजीविनः ब्राह्मणाः यस्मिन् देशे सः ब्राह्मणकः इति। तर्हि आयुधजीविविषय ब्राह्मणशब्दात् प्रथमान्तात् अस्मिन् इत्यर्थे कन् निपात्यते इत्यर्थः इति प्रथमः अर्थः। तत्र अर्थद्वयं, तत्र शब्दद्वयं निपात्यते। प्रथमः शब्दः आयुधजीविविषय ब्राह्मणशब्दात्, आयुधजीविविषयः, आयुधजीवी इत्यर्थे ब्राह्मणशब्दः, तस्मात् प्रथमान्तात् अस्मिन् अर्थे किं भवति, कन्निपात्यते, कन्निपात्यते इति एकम्। तर्हि तत्र आयुधजीविनः ब्राह्मणाः संज्ञा अस्ति। यस्मिन् देशे, सः देशः कथं जानीयात् संज्ञा तस्य, ब्राह्मणकः देशः इति। ब्राह्मणकः देशः इत्युक्ते तस्मिन् देशे ब्राह्मणाः आयुधजीविनः सन्ति इत्यर्थः इति एकः। अपरं तु उष्णिका, उष्णिका नाम यवागु, लप्सि, उष्णिका इत्युच्यते। उष्णिका इति लप्सि। तत्र अल्पम् अन्नं जलम् अधिकं भवति, तर्हि तद् अल्पम् अन्नं यस्यां सा उष्णिका इति अल्पान्नशब्दस्य उष्णादेशः निपात्यते। अत्र अल्पान्न उष्णशब्दः हॉट, गरम, तस्मिन् अर्थे नास्ति। अल्पान्नशब्दस्य उष्णशब्दः निपातितः अस्ति कस्मिन् अर्थे, अल्पान्नशब्दः, अल्पम् अन्नं यस्यां सा उष्णिका, तत्र जलम् अधिकमस्ति, अन्नं न्यूनमस्ति, तर्हि तादृश उष्णिका, तद् उष्णिका इत्युच्यते। तर्हि अल्पान्नशब्दस्य स्थाने उष्ण आदेशः निपात्यते। अल्पान्न प्लस कन् इति भवति, अल्पान्न प्लस कन्। तर्हि अल्प अन्न, अल्पान्न, तस्य स्थाने किं निपात्यते, उष्ण इति शब्दः निपात्यते। तर्हि उष्णक,
अल्पान्न शब्दात् प्रथमान्तात् अस्मिन्नित्यर्थे कन् प्रत्ययः प्रकृतेः उष्ण आदेशस्य निपात्यते इत्यर्थः। द्वितीयः भागः सूत्रस्य शब्दद्वयमस्ति इति उक्तं खलु, तत्र प्रथमार्थः समाप्तः, अयं तु द्वितीयः अर्थः। द्वितीयः शब्दः अल्पान्न शब्दात् प्रथमान्तात् अस्मिन् इत्यर्थे कन् प्रत्ययः प्रकृतेः अर्थात् अल्पान्न इति प्रकृति, तस्य स्थाने उष्णादेशः उष्णशब्दः आदिष्टः भवति इति निपात्यते इत्यर्थः। सो उष्णक अजाद्यदष्ट अप् इति सूत्रेण टाप् प्रत्ययः उष्णक इति भवति। प्रत्ययस्तात् कात् पूर्वस्य ताप्यसुपः इति सूत्रेण इकारादेशः भवति, उष्णिका इति रूपं भवति। तावदेव अस्ति। उष्णिका इत्युक्ते अल्पान्नयुक्तं युक्ता यवागु इत्यर्थः। यवागु अग्रिमं सूत्रं शीतोष्णाभ्यां कारिणी इति अग्रिमं सूत्रं। शीतोष्णाभ्यां कारिणी द्विपदं सूत्रं। शीतोष्णाभ्यां कारिणी, कारिणी इत्युक्ते कार्यं करोति इत्यर्थे। कारि कारिन् इति शब्दः, यः कार्यं करोति सः कारिन्, तस्मिन् इति सप्तम्यां कारिणी। कारिणी कन् इति अनुवर्तते, तत्र सूत्रार्थः द्वितीया समर्थ क्रियाविशेषणवाची। किं किं शीत उष्ण इति प्रातिपदिकद्वयं, तस्मात् कारिणीवाच्ये कन् प्रत्ययः स्यात् इत्यर्थः। यदा किं पश्यतु, शीतकः इति, शीतकः इत्युक्ते अद्य किमपि कार्यं वदति तर्हि एकसप्ताहानन्तरं यः करोति सः शीतकः। शीतं करोति इति शीतकः अलसः इत्यर्थः। उष्णं करोति इति उष्णकः इत्युक्ते शीघ्रकारी इत्यर्थः। एकं कार्यं वदति सः सत्वरं करोति तर्हि सः शीघ्र उष्णकः। यः कार्यं वदति सः न करोति, कदाचित् बहुकालानन्तरं करोति, सः अलसः शीतकः इति शब्दद्वयं। शीतकः अनन्तरम् उष्णकः इति शब्दद्वयस्य व्युत्पत्तिः अस्ति अत्र। शीतकः अलसः, उष्णं करोति इति उष्णकः शीघ्रकारी इत्यर्थः। तत्र पश्यामः, तस्य पश्यतु, तत्र शीतको अलसः, तत्र शीतमिव शीतं मन्दम् इत्यर्थः। अत्र शीतशब्दस्य मन्दम् इत्यर्थे शीतशब्दस्य वयं वदामः खलु बहु ठण्डा है, बहु ठण्डा है इत्युक्ते सः फ्रिड्ज् मध्ये उपविष्टः इदानीं बहिरागतः इत्यर्थः नास्ति। तत्र तस्य ठण्डत्वं नाम कार्ये आलस्यम् इत्यर्थः, न तु तस्य शरीरे बहु शैत्यम् इति तथा अर्थः नास्ति। भावः कार्यप्रवृत्तौ तत्र आलस्यम् इति दर्शयितुं बहुत ठंडा आदमी है इति वयं वदामः। सामान्यतः अस्ति प्रयोगः। उष्णमिव वो बहुत गरम है इति वदति, बहुत गरम है मतलब शीघ्रकारी अस्ति, सः बहु शीघ्रं कार्यं करोति, तर्हि उष्णमिव उष्णं शीघ्रम् इत्यर्थः। आभ्यां क्रियाविशेषणाभ्यां द्वितीयाभ्यां कन् प्रत्ययः स्यात् इत्यर्थः। कन् प्रत्ययः स्यात् इत्यर्थः। पश्यतु, यः पश्यतु तस्य विवरणं दत्तं, यः आशुकर्तव्यान् अर्थान् चिरेण करोति सः शीतः इत्युच्यते। अर्थात् आशुकरणीयमस्ति कार्यम्, आशुकरणीयं कार्यं चिरेण करोति, सः बहु समयं स्वीकृत्य करोति, तर्हि सः शीतकः।
यस्तु अनाशु कर्तव्यान् आशु एव करोति सः उष्णकः इति भाष्यमस्ति। पश्यतु, किञ्चित् विलम्बेन अपि कर्तुं शक्यते, तादृशं कार्यमस्ति, परन्तु सः शीघ्रं समापयति, सः उष्णकः इति। तत्र भावः किञ्चित् भिन्नः अस्ति। शीघ्रं यत् करणीयं तद् बहु विलम्बेन करोति चेत् शीतकः, यद् विलम्बेन कर्तुं शक्यमस्ति परन्तु तदपि कार्यं यः शीघ्रं करोति समापयति सः तु किं भवति, सः उष्णकः भवति इति तत्र तस्मिन् अर्थे कप्रत्ययः भवति। तर्हि शीतशब्दात् आलसी, आलसी इत्यर्थे शीतकः, शीतशब्दात् कन् प्रत्ययः शीतक किमस्ति इदानीं, रैट्, ओके, तर्हि उष्णकः इति शब्दः, उष्णकन् उष्णकन्। अग्रिम एकं सूत्रमस्ति, तदेवमेवमस्ति, अधिकम् इति एकं सूत्रमस्ति। अध्यारूढशब्दात् कन् उत्तरपदलोपश्च एकम् अधिकम् इति शब्दस्य व्युत्पत्तिं दर्शयति। अध्यारूढशब्दः भवति, अध्या आरूढ, अधि आरूढ इति शब्दः। अध्यारूढ इति शब्दात् किं भवति, कन् प्रत्ययः भवति, उत्तरपदस्य लोपः अपि भवति। उत्तरपदं नाम आरूढ इत्यस्य लोपः भवति, तर्हि अधिकम् इति शब्दः निपात्यते। तर्हि अधिकम् इति शब्दस्य निष्पत्तिं दर्शयति। कथं, तत् मूलतः स शब्दः अस्ति अध्यारूढः इति, कन् प्रत्ययविधायकं सूत्रं। निपातितशब्दः अध्यारूढ इति शब्दः, तस्मिन् उत्तरपदम् आरूढशब्दः, तस्य लोपः, कन् प्रत्ययः च निपातितः। अधिकम् अर्थः तु स्पष्टः, अधिकम् इत्यर्थे अधिकम् इति शब्दस्य व्युत्पत्तिः एवं भवति। मूलशब्दः अस्ति अध्यारूढः, तर्हि कन् प्रत्ययः भवति, आरूढशब्दस्य लोपः अपि भवति, निपातितः, एवं शब्दः निष्पद्यते, अधिकम् इति निष्पद्यते। व्युत्पादनमात्रमिदं शुद्धरूढ एव अयम् इति बोध्यं। रूढशब्दः एषः, अस्मिन् अर्थे बहु रूढः अस्ति अधिकम् इति। अध्यारूढ इति शब्दे तस्य प्रयोगः नास्ति, अधिकम् इत्येव अर्थे तस्य प्रयोगः रूढः अस्ति, प्रसिद्धमस्ति। अनुकाभिकाभीकः कमिता इति किमस्ति, अनुकाभिकाभीकः, अनुकाभिकाभीकः कमिता इति। अनुक अभिक अभीक इति शब्दत्रयम्। अनुक अभिक अभीक इति समाहारद्वन्द्वः। कमिता यः कामयति, कामनां करोति, अनुकामयते इत्यर्थे तत्र कमिता इति शब्दः। अनुक अभिक अभीक इति शब्दत्रयम्। तत्र तेभ्यः शब्देभ्यः किं भवति, अन्वभिभ्यां कन् अभेः पाक्षिको दीर्घश्च, अन्वभिभ्याम् इति उक्तम्। अन्वभिभ्याम्, अन्वभिभ्याम् इत्युक्ते तत्र अनु उपसर्गपूर्वक सूत्रार्थं वयं पश्यामः। त्रयाणां शब्दानां निपातनमस्ति अत्र कमिता इत्यर्थे। कमिता इत्यर्थे त्रयाणां शब्दानां निपातनम्। अनुकः अभिकः अभीकः। अनुक अभिक अभीक, तत्र केवलं
एकं प्रकृति प्रत्यय कल्पनां वयं कुर्मः निपातितः शब्दः तेन तद् महत्वपूर्णं नास्ति तथापि अनुक इति अनु उपसर्गः ततः कन् प्रत्ययः अनुक इति शब्दः भवति अनु उपसर्गात् कन् प्रत्ययः भवति चेत् अनुक इति शब्दः भवति कामना यः कामनां करोति इत्यर्थे अनुकः अभिकः इति शब्दः अस्ति कामुकः कामुकः अथवा क्रूरः इत्यर्थे अभिकः इति शब्दः अभि कामयते इत्यर्थे अभिशब्दः अनन्तरं कन् प्रत्ययः अभिकः एवमेव तृतीयः शब्दः अभीकः अभि इति उपसर्गः तत्र दीर्घः अपि निपातितः भवति अभीकः इति अभिक पुनः तत्र दीर्घः अपि निपातितः अभीकः इति भवति एवम् अनुकामयते इति अनुकः अभिकामयते इति अभिकः अभीकः तृतीयमस्ति तत्र पाक्षिकः दीर्घः अस्ति अर्थात् तत्र दीर्घपक्षे अभीकः दीर्घाभावपक्षे अभिकः इति तत्र रूपद्वयं भवति अन्वभ्याम् अन्ववभ्याम् अनु अभि अन्वभिभ्याम् इति अनु इति उपसर्गः अभि इति उपसर्गः कन् इति सूत्रार्थः अनु अभिभ्यां कन् अभेः पाक्षिको दीर्घश्च अभि इत्यस्य वैकल्पिकः दीर्घः च भवति इति सूत्रार्थः स्पष्टः अस्ति पश्यतु अनु अनन्तरम् अभि इति शब्दद्वयं उपसर्गद्वयं तस्मात् कन् अभेः पाक्षिकः दीर्घः भवति चेत् अभीक इति रूपं भवति दीर्घः न भवति चेत् अभिक इति रूपं भवति इति तत्र पार्श्वेन अन्विच्छति इति अग्रिमं सूत्रम् पार्श्वेन अन्विच्छति पार्श्वेन अन्विच्छति वदतु पदच्छेदः कथमस्ति पार्श्वेन अन्विच्छति इति पदच्छेदः तत्र किमस्ति पार्श्वेन अन्विच्छति अनृजुरूपायः पार्श्वं ऋजु उपायः इत्युक्ते सीधा सीधा काम करना अनृजु उपायः इत्युक्ते उल्टा पुल्टा करना अनृजुरूपायः इति तत्र कुत्रचिदेवं हिन्दी भाषायामेव तस्य सौन्दर्यं भवति संस्कृतेन तस्य भावाविष्कारे कदाचित् कुत्रचित् कष्टं भवति तद् भवतां मनसि तस्य शब्दस्फोटः न भवति अर्थात् अवगमनं तस्य तद् अस्माकं नेचुरली मम तु भवति भवताम् अभ्यासस्य अहं न जानामि तस्मिन् विषये अस्तु पार्श्वेन अन्विच्छति इति अनृजुरूपायः पार्श्वं तेन अन्विच्छति इति पार्श्विकः तृतीयान्तात् पार्श्वशब्दात् अन्विच्छति इत्यर्थे संज्ञायां कन् स्यात् इत्यर्थः सूत्रार्थः द्रष्टव्यः अत्र अस्ति तृतीयान्तात् पार्श्वशब्दात् अन्विच्छति इत्यर्थे संज्ञायाम् अन्विच्छति इत्यर्थे कुटिल उपायेन पार्श्वेन अन्विच्छति इत्युक्ते कुटिल उपायेन यः द्रव्योपार्जनं कर्तुम् इच्छति स पार्श्वे साइड ट्रैक मध्ये यः गच्छति सः साक्षात् न तर्हि
सः भवति पार्श्विकः इति भवति। पार्श्विकः इत्युक्ते यः कुटिलोपायैः द्रव्योपार्जनं कर्तुम् इच्छति सः अस्ति पार्श्विकः। पार्श्विकः इति अस्तु। तर्हि पश्यतु, तत्र सूत्रार्थः उक्तः मया। तृतीयान्तात् पार्श्वशब्दात् अन्विच्छति इत्यर्थे संज्ञायां कन् स्यात् इत्यर्थः। अन्वेषणं नाम मार्गणम् इति। पार्श्वमिव पार्श्वम् इति सर्वमनोरमायाम् अस्ति। ऋजु उपायेन अन्वेष्टव्यान् अर्थान् यः अनृजुना उपायेन अन्विच्छति सः पार्श्वकः इति भाष्यम्। भाष्यमस्ति तत्र। भाष्यं पश्यतु किमस्ति। ऋजु उपायेन अन्वेष्टव्यान् अर्थान्, अर्थात् सरलरूपेण साक्षात् विहितमार्गेण यद् अन्वेष्टव्यमस्ति स्वीकर्तव्यमस्ति तत् कार्यं यः अनृजुना उपायेन अर्थात् कुटिलमार्गेण यः कर्तुम् इच्छति सः पार्श्वकः इति भाष्यम्। पार्श्वकः इति भवति सः। पार्श्वकः इति भवति अनृजुरिति। तावदेव अस्ति तत्र। पार्श्वशब्दात् पार्श्वकः इति शब्दः भवति। अग्रिमः शब्दः अयशूलदण्डाजिनाभ्यां ठक्ठञौ इति अग्रिमं सूत्रम्। अयशूलदण्डाजिनाभ्यां ठक्ठञौ इति। ठक् प्रत्ययः ठञ् प्रत्ययः इति प्रत्ययद्वयं विधायकं सूत्रम्। अयशूलदण्डाजिनाभ्यां ठक्ठञौ इति द्विपदं सूत्रम्। तत्र कथमस्ति। तृतीया समर्थ अयशूलशब्दः दण्डाजिनशब्दः इति प्रातिपदिकद्वयम्। अयशूल इति प्रातिपदिकम्, अयशूलशब्दः तीक्ष्ण उपायः इति लक्षणया स्वीकर्तव्यम् अस्माभिः। तत्र अयशूलशब्दः एवं न स्वीकरणीयं। तत्र शूल इत्यर्थे नास्ति, तीक्ष्णः उपायः इत्यर्थे अयशूलशब्दस्य प्रयोगः दत्तः अस्ति। तीक्ष्ण उपायेन यः मृदुना उपायेन अन्वेष्टव्यान् अर्थान् तीक्ष्णेन उपायेन अन्विच्छति सः आयशूलिकः इति अस्ति। आयशूलिकः। यदा वयं वदामः यदा एक टाच्नी उपयुज्य यत् कार्यं कर्तुं शक्नोति तस्य कृते सः कुराड् उपयोगं करोति तर्हि सः वस्तुतः आयशूलिकः इति। आयशूलिकः इति लघुना उपायेन मृदुना उपायेन यत् कार्यं भवति तत् कार्यं तीक्ष्णोपायेन करोति सः आयशूलिकः इति तस्य नाम। आयशूलिकः। अस्तु। तर्हि आयशूलमिव अयशूलम् इति साहसम् इत्यर्थः। अयशूलम् इत्यस्य अत्र साहसम् इत्यर्थः। तत्र अयशूल दण्डाजिन आभ्यां तृतीयान्ताभ्याम् अन्विच्छति इत्यर्थे संज्ञाय ठक् प्रत्ययः ठञ् प्रत्ययः च स्तः। यः मृदुनोपायेन अन्वेष्टव्यान् अर्थान् तीक्ष्णोपायेन अन्विच्छति सः ठक् अथवा ठञ् प्रत्ययः भवति चेत् आयशूलिक इति भवति। आदिवृद्धि अनन्तरम् इक आदेशः, तस्य स्थाने इक आदेशः आयशूलिक इति भवति। साहसिकः इत्यर्थः। आयशूलिकः इत्युक्ते साहसिकः इत्यर्थः। द्वितीयः शब्दः अस्ति दण्डाजिनम्। दण्डाजिनम् इत्युक्ते दम्भः। तेन अन्विच्छति इति दाण्डाजिनिकः। दाण्डाजिनिकः। दाण्डाजिनशब्दः कस्मिन् अर्थे। दम्भार्थत्वात् दण्डाजिनशब्दः दम्भे लाक्षणिक इत्यर्थः। यः दण्डाजिनेन अन्विच्छति इति अर्थात् सः कः अर्थः तस्य यः दण्ड अनन्तरं मृगचर्म इत्यादिकं धारणं कृत्वा यः मूर्खः इति दण्डाजिनः इति दण्डाजनिकः इति बहु प्रशंसा नास्ति। केवलं किं भवति
दण्डं हस्ते गृह्णाति, मृगचर्म धरति, एवमेवं कृत्वा मार्गे भ्रमणं कृत्वा जनान् वञ्चयति। सः कः अस्ति? दाण्डाजिनिकः इति भवति। दाण्डाजिनिकः एवं ब्रह्मचारी अथवा सन्यासी इत्यादि वेशभूषां कृत्वा केवलं कमण्डलु इत्यादिकं धृत्वा आदिनं सः भिक्षाटनं करोति, तादृशः जनः सः भवति। यथा रावणः दण्डाजिनिकः अभवत् सीतापहरणकाले। सीतापहरणकाले रावणः दण्डाजिनिकः आसीत्, स्मरति खलु? सः एवमेव आगत्य सीताम् अपहृतवान्। तर्हि कपटवेषधारी इत्यर्थे दाण्डाजिनिकः इति प्रयोगः भवति। दाण्डाजिनिकः दण्डाजिन शब्दात् ठक् प्रत्ययः वा भवतु ठञ् प्रत्ययः वा भवतु आदिवृत्तिः भवति, आदेशः भवति। तत्र प्रत्ययद्वयोः प्रयोगेण केवलं स्वरभेदः अस्ति, अन्य शब्दभेदः नास्ति। पदे पदसिद्धौ भेदः नास्ति, समानमेव अस्ति। अग्रे तावदिथं ग्रहणम् इति लुक्वा इति। तावदिथं ग्रहणम् इति लुक्वा इति अग्रिमं सूत्रम्। कन् स्यात् पूरणप्रत्ययस्य च लुक्वा स्यात्। द्वितीयकं द्विकं वा ग्रहणं देवदत्तस्य द्वितीयेन रूपेण ग्रहणम् इत्यर्थः। मां पश्यामि, एतद् वयम् इदानीम् अत्र तिष्ठामः। मम कण्ठस्य सम्यक्